श्रीलाङ्गुलास्त्रशत्रुञ्जयस्तोत्रम् ॐ हनुमन्तं महावीरं वायुतुल्यपराक्रम मम कार्यार्थमागच्छ प्रणमामि विनियोगः ॐ अस्य श्रीहनुमच्छत्रुञ्जयस्तोत्रमालामन्त्रस्य श्रीरामचन्द्र ऋषिः नाना छन्दासि श्रीमन्महावीरो हनुमानदेवतामारुतात्मज इति हसौं बीजम् अञ्जनीसूनुरिति हंफ्रें शक्तिः ॐ हां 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 इति कीलकम् श्रीरामभक्त ह्राम् इति प्राणः श्रीरामलक्ष्मण आनन्दकर ह्रां ह्रीं ह्रूं इति जीवः मम रातिपराजयनिमित्तशत्रुञ्जयस्तोत्रमालामन्त्रजपे विनियोगः करन्यासः ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फें ख्फें हस्खें ह्सौं नमो हनुमते अङ्गुष्ठाभ्यां नमः इति बीजादौ सर्वत्र संयोज्य रामदूताय तर्जिनीभ्यां नमः लक्ष्मणप्राणदात्रे मध्यमाभ्यां नमः अञ्जलिसुनवे अनामिकाभ्यां नमः सीताशोकविनाशाय कनिष्ठिकाभ्यां नमः लङ्काप्रासादभञ्जनाय करतलपृष्टाभ्यां नमः हृदियादिषडङ्गन्यासः ॐ हनुमते हृदयाय नमः रामदूताय शीर्षे स्वाहा लक्ष्मणप्राणदात्रे शिखाय वषट् अञ्जनीसुनरे कवचाय हुं सीताशोकविनाशिने नेत्रत्रयाय वौषट् अस्त्राय फट् ध्यानः ध्यायेद्बालदिवाकरदितिनिभम् देवारिदर्पापहम् देवेन्द्रप्रमुखे प्रमुखे प्रशस्तयशसं दे दीप्यमाणं रुचा सुग्रीवादि समस्तवानर् युतं प्रियं संरक्त अरुणलोचनं पवनजं पीताम्बरालङ्कृतं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानर्यूथमुख्यं श्रीरामदूतं शरणं प्रपद्येत् वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धमुपशङ्क पारावारपराक्रमं वामहस्तं गदायुक्तं पाशहस्तं कमण्डलुम् उद्यदक्षिनिर्दोर्दण्ड हनुमन्तं विचिन्तयेत् मालामन्त्र ॐ ऐं श्रीं ह्रां ह्रीं ह्रूं स्फें ख्फें ह्स्खें ह्सौं नमो हनुमते त्रैलोक्या आक्रमण पराक्रम श्रीराम भक्त मम पर्व शत्रूंचवर्णसंभवान नपुसकान भूत नाना नानादूरस्थ समीपस्थान नानानामधेया नानाशक जातीकान कलत्रपुत मित्रभृत बंधुसुहृतसमेतान प्रभुशक्तीसंतान धनधान्यादिसंपत्तीयुन राजपुत्रो राज्य, सेवकान मंत्री सचिव सखिन आत्याण त्वरया एता दिनावधि नाना उपायेर, मारे मारय शस्त्रे छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय अक्षय आक्रमणेन अनेन शिलातले शिलातलेत्रोटय आत्रोटय घातय घातय वध वध भूतसख्य भक्षय क्रुद्धचेत बिदारे बिदारे देशादस्माुच्चाटय उच्चाटे, उच्चाटे पिशाचव्रंशय भयातुरान् भ्रामे भ्रामे भयातुरान विसा सद्यकु सद्ध्या भस्मीभूताभुल उद्दुल भक्तजन वत्सल मामेनश्च एनंच रक्ष, रक्ष हाम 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 हुम हु हुम घे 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 हुं फट् स्वाहा ॐ नमो हनुमते महाबलपराक्रमाय महाविपत्तिनिवारकाय भक्तजनमनकामनाकल्पद्रुमाय दुष्टजनमनोरथस्तम्भनाय प्रभञ्जनप्राणप्रियाय स्वाहा ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्र मम शत्रून् शूलेन छेदय छेदय अग्निना ज्वालय ज्वालय दाहय दाहय उच्चाटय उच्चाटय ुं फट् स्वाहा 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 अथ श्रीलाङ्गुलास्त्रशत्रुञ्जयस्तोत्रम् ॐ हनुमते नमः श्रीमन्त हनुमन्तमार्तरिपुभि भूभृतरुभ्राजितं चाल्यजपालधिबन्धवैरिनिचयं चामिकर आर्द्रप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनम् हृभङ्गमङ्गस्फुरत् प्रौद्यच्चण्डमयुखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जनीयुक्तदेहं विदेहात्मजाप्राणाधीशपदरविन्दनिरन्तं स्वान्तं कृतान्तं द्विशां ध्यात्वैवं समराङ्गणस्थितमथानियस्वहृत्पङ्कजे सम्पूज्य अखिलपूजनोक्तविधीनाम् सम्प्रार्थयेत्प्रार्थितम् ॐ हनुमन् अञ्जनीसूनो महाबलपराक्रम लोलल्लाङ्गुलपातेन मम रातिन्निपातय मर्कटाधिपमार्तण्डमण्डलग्रासकारक लोलल्लाङ्गुलपातेन मम रातिनिपातय अक्षक्षपलपिङ्गाक्ष क्षितिशोकक्षयङ्कर लोलल्लाङ्गुलपातेन मम रातिन्निपातय रुद्रावतार संसार दुःखभारपहारक लोलल्लाङ्गुलपातेन मम रातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गुलपातेन मम रातिन्निपातय बालिकोपद्रवक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गुलपातेन मम रातिन्निपातय सीताविरहवारीश मग्नसीतेश तारक लोलल्लाङ्गुलपातेन मम रातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्धन लोलल्लाङ्गुलपातेन मम रातिन्निपातय ग्रस्ताशेष जगस्वास्थ्य राक्षस अम्भोधि मन्द लोलल्लाङ्गुलपातेन मम रातिन्निपातय कुच्छगुच्छस्फुरदुम अनलदग्धारिपत्तन लोलल्लाङ्गुलपातेन मम रातिन्निपातय जगन्मनो दुरुलङ्घ्य पारावारविलङ्घन लोलल्लाङ्गुलपातेन मम रातिन्निपातय स्मृतमात्रसमस्तेष्ट पूरकप्रणतप्रिय लोलल्लाङ्गुलपातेन मम रातिन्निपातय रात्रिञ्चरचमोराशि कर्तनेकविकर्तन लोलल्लाङ्गुलपातेन मम रातिन्निपातय जानकी जानकी जानी प्रेमपात्रपरन्तप लोलल्लाङ्गुलपातेन मम रातिन्निपातय भीमाधिकमहावीर वीरवेशावतारक लोलल्लाङ्गुलपातेन मम रातिन्निपातय वैदेही विरह क्लान्त रामरोशेक विग्रह लोलल्लाङ्गुलपातेन मम रातिन्निपातय वज्राङ्गनखदंष्ट्रेश वज्रावकुण्ठन लोलल्लाङ्गुलपातेन मम रातिन्निपातय अखर्वगर्वगन्धर्व पर्वत उद्भेदनस्वर लोलल्लाङ्गुलपातेन मम रातिन्निपातय लक्ष्मणप्राणसन्त्रान् त्रातः तीक्ष्ण करान्वय लोलल्लाङ्गुलपातेन मम रातिन्निपातय रामाधिप्रयोगार्थ भरताधि आर्तिनाशन लोलल्लाङ्गुलपातेन मम रातिन्निपातय द्रोणाचलसमुत्क्षेप समुत्क्षिप्त अरिवैभव लोलल्लाङ्गुलपातेन मम रातिन्निपातय सीताशीर्वादसम्पन्न समस्त अवयवक्षत लोलल्लाङ्गुलपातेन मम रातिन्निपातय इत्येवम् अश्वल उपविष्ट शत्रुञ्जयं नाम पठेस्तवं यः स शीघ्रमेव अस्तु समस्तशत्रुः प्रमोदते मारुतजप्रसादात् इति स्तोत्रम्